ओम ओम गणानां वा गणपातमवामहे कविकारीणां मोपत्रवद्भवं चेद्वराजं ब्रह्मणस्पदान सन्नद्धोदवे सिरदागानं गणपति गणदत्तामः परिविक्कविक्कवीनां नरदेहक्रियते इन्दनारे महा वक्रमागमं नित्यमस्य हरि ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याय सर्व विघ्नोपशान्तये वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ देवेदं कुरु मे देव सर्वकारेषु सर्वतः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याय सर्व विघ्नोपशान्तये वेङ्कटेशो वासुदेवो प्रत्यङ्गामितविक्रमां शङ्करणं शेषाद्रिपदेव च जनार्दनपद्मनाभो वेङ्कटाचलवासनः वृष्टिकर्तो जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्ण केशवो गणत्वजः भयो वामनश्चैव नारायणः श्रीरथ पुण्डरीकाक्षो सरपति गोसुतो हरिः श्रीनरसिंहो वासिंहो धूम्राकारप्रातः भूधर पुरुषोत्तमं भोगपितृवेदान्तो ब्रह्मदेनां कृष्णः श्रीनरसिंहभूतानां वैकुण्ठनाथनां ते रामो रामद्रश्य गोवन्देकमुद्रा भूतापादोगरावाच श्रीनिवासस्य प्रियक्षितानन्दगोविन्दो कृष्णवेङ्कटनायक सर्वदेवेकजनं सर्वदेवेकदेवतं नमस्तदेव कवचं सर्वदेह शिखामणिः श्रीमद् वेङ्कटनाथाय श्रीनिवासाहिते नमः हरिः ओम त्रिकोणबोधगुरुयेतवयोक्तिपारागवारिनाग्यविजमाजरप्रसन्तिके पूर्वोत्तर नितरङ्गजरब्धुवं तां देवादिदेवितवरङ्ग्रिपयोजलग्न देवेकवेदगुणकोटिजगत्सत्त्व निजोजभावं गणग्रगणेशमेतां दुर्वादिजापरीले राघवेन्द्र वाग्देवतां दुर्दवं विमले करोतु श्रीराघवेन्द्रस्तकलप्रसाद गोपालकञ्जध्वजभक्तिमद्भ्यः अगाधजम्बेन्द्रदत्तिमद्भ्यां प्रमातुरेन्द्रो पतमां तदायं श्रीराघवेन्द्रो हरिपादकञ्च निषेवनानत्वसमस्तसम्पदो देवस्त्रभावो त्रिदग्धमोऽयं विष्टप्रदो मे ददन्तभूयात् भव्यस्वरूपो भवदुःखदूर तन्दाकितरियस्वगतैरशाले समस्तर्जननिग्रहेतुः दत्तयोपप्लवदन्दसेतुः निरक्तदोषो निरभद्रवेदः प्रत्यक्तिमो तत्त्वनिदानवाजः विद्याप्रतिज्ञे महाविशेषो वाग्वैक्वलेनिर्वौवचेतः गन्तानसन्तत्परिशुद्धभक्त्ये विज्ञानवादे सुभाषवादे नत्वा शरीर तमस्तदोषः नत्वा दुरोर्या गुरुराघवेन्द्रः नत्वा दुरोर्या गुरुराघवेन्द्रः यत्वा दोदकदन्दक दुरदय मुख्यापदासादितः वैज्ञानोत्तमपुण्यसङ्गमः प्रख्यातपुण्यभः कृष्णाबद्धगणाचनो भयमः वन्द्यानुत्तप्रदो वेन्दस्पन्द्रमद्रितो ग्रमः पापापास्तंतये यत्पादरिदादरिबोधिताङ्गाय यत्पादपद्मतुभागतमानताये यत्पादं किरणकिरणवाजः मज्जरधनं विरतकामभूतं सर्वतन्त्रो देवत्वमतवर्धनः विजयन्द्रगणाब्जोज वृन्दवरपुत्रिकः श्रीराघवेन्द्रो गिरिराज गुरुर्नैश्चापयापः ज्ञानभक्तिरुद्धायो निशस्त्रे पुण्यवर्धनः प्रतिवाजे स्वान्त वेदनागरो गुरुः सर्वविज्ञाप्रविण्येनो राघवेन्द्राण विद्यते अपरते श्रीक्षेक्षभावयः अपेक्षप्रदातान्यो राघवेन्द्राण विद्यते दिगादक्षिणवैराग्य वाक्पाणमुगाग्रः शापानग्रशक्तोनो राघवेन्द्राण विद्यते अज्ञानविभ्रान्ति शब्दयामनिश्चयः कम्दहरः च कौण्ड्य मुखायेतेन दुर्भुव दोषान्ति राजमायान्ति राघवेन्द्रप्रसाद ओम श्रीराघवेन्द्राय नमः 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 इष्टिष्टार्थमन्त्रदा जपितात्मानदानित्यं दृष्टार्थाकेन संशयः यो वत्या गुरुराघवेन्द्रचरण गन्धं धरण्ण पडेत स्तोत्रं दिव्यं ददायोमे सच्चादकं किञ्चना किञ्चित्तावदेति कमलानाथप्रदादोदयात् ये ते जलदरानि बोधरद्रा साक्ष्यः स्तोत्रे श्रीराघवेन्द्राय गुरुराज्यप्रसादः तं स्तोत्रमिदं पुण्यप्रेमत्यर्पणामि पूज्याय राघवेन्द्राय सत्यधर्मरताय च परिजा कल्पवृक्षाय नमतां कामधेनवे आपादमूलपरिगन्धं गुरो रामाकृतिस्मरे तेन विघ्नः प्रणश्यन्ति सिद्ध्यन्ति न मनोरथाः हरिः ओम श्रीराम राम रामेति
भवनित भगवन् नोरितां निर्मलित्यामि राजानित्रा तत्गुणगणप्रातिं जायते माश्वदेव ओम तन्नो मित्रश्यां वरुणः तन्नो भूतर्यमां जन्नगिन्द्रो बृहस्पतिः तन्नो ब्रह्मः नमो ब्रह्मणे नमस्ते वायो तामेव प्रत्यक्षं ब्रह्माणे तामेव प्रत्यक्षं ब्रह्म वदिष्यामि मृतं वदिष्यामि सत्यं वदिष्यामि तन्मा भवत तद्भक्तार भवत अवतु मां अवत भक्तारम् ॐ शान्तिः हरिः ॐ हिरण्यवर्णामृणिन्तु वर्णितुं तन्दा हिरण्ये लक्ष्मीं जातवेदो महावः तान्मः जातवेदो लक्ष्मीमरगामिनीः अस्याप्रणदयं यः पुरुषः नम् अश्वपूर्वामृतमध्यास्मिनः न प्रमोदे प्रियं देवे पुरप्रेत्रिमहादेवी नागाकार भास्व जनं दें गर्भां गर्भयन्ति पत्नीतावत्कौरणास्तामिवोपक्वयत्रियं मनसकामकामोः वाचश्चत्यमदेवे पशूना रुपन्यस्य मगत्रेहं जगदामजः कच्चमेन प्रजा भूत्वा महेशं करगर्धमाम् प्रियं भाषिय मे कुरे मातरं पद्ममालिने त्रिवर्तश्चमाय समारोह जमाविधात्मवां दे दानं धनुपुत्रलाभं संवत्सरं दीर्घमायुः गन्धद्वारामुदारेजानिष्टपुट्टां विरेशिनेः ईश्वरेहं नरभूतानां कामिहोमक्वय श्रियं हरि ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् ओम वक्रं वीरमहाविष्णं ज्वलन्तं धरवदमगं नरसिंहं वीरं भद्रं मृत्युनमाम्यहम् नारायणाय गुणधर्माय विष्णुवदकेन्द्रयोनिरुक्तदाय ज्ञानप्रदाय सत्कारणाय नमो नमस्ते श्रीराम राम रामे रमे राम नमोर्मेण सुनादुर्गं राम रामे श्रीराम राम रामे रमे राम नमोर्मेण सुनादुर्गं राम रामे श्रीराम राम रामे रमे राम नमोर्मेण सुनादुर्गं राम रामे श्रीराम राम रामे रमे राम नमोर्मेण सुनादुर्गं राम रामे भक्तवल्लभाय गुरुगोविन्दपुराणे वेदं गुरुदेव धर्मकारे गुरुपरा कृपामलं विष्णुं विष्णुवर्णं धर्म विष्णोप शान्तये ओम त्रं तिष्ठनमुपयं द्रवागोतवस्तभ्यं दत्तावणित्यवन्यो विगम्बदाः दाधरवराः अपलायन् त्वाम् ओम अपलायन् त्वाम् पूज्याय राघवेन्द्राय सत्यधर्मरदाय च परितां कल्पवृक्षाय नमतां कामधेनवे पूज्याय राघवेन्द्राय सत्यधर्मरदाय च परितां कल्पवृक्षाय नमतां कामधेनवे गुरुवादित्तां निर्वे विष्णुमिन्द्रवे श्रीराघवेन्द्र गुरुवे नमो अत्यन्तदयालवे मोकोऽपि यत्प्रसादेन मुकुन्दजगनायते राजराजते ऋत्युः राघवेन्द्रं तमाश्रयेत्